नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्